द्वादशलिङ्गस्तोत्रम्। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तम् अर्जुनं मल्लिकपूर्वमेनं नमामि संसारसमुद्रसेतुम्। अवन्तिकाभ्यां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहं सुरेशं। कावेरिकानर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्तम् ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे पारलिकाविधाने सदाशिवं तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं सततं स्मरामि। आमर्दसज्ञे नगरे च रम्ये विभूतिशाङ्घं विविधैश्च भोगैः। आमर्दसङ्घे नगरे च रम्ये विभूषिताङ्गं विविधैश्च भोगैः। सद्भुक्तिमुक्तिप्रदमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमानन्दनाथं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। यो डाकिनीशाकिनिकासमाजे निषेव्य सामाण पिशिताश्चनैश्च। यो डाकिनीशाकिनिकासमाजे निषेव्यमाण पिशिताश्चनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। श्रीताम्रणी पर्णि जगराशियोगे श्रीताम्रपर्णि जगराशियोगे निबद्धयसेतुं निशिभिर्वपत्रै श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरीतीर पवित्रदेशे यद्दर्शनात्पातकजातनाशः प्रजायते त्र्यम्बकम् ईशमीडे। हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रै सुरासुरैर्यक्षमहोरगात्रै केदारसंज्ञं शिवमीशमीडे। येरापुरीरभ्य शिवालयेऽस्मिन् सन्मुल्यसन्तं त्रिजगद्वरेण्यं वन्दे महोदारतरं भभावं सदाशिवं तं विष्णेश्वराख्यम्। एतानि लिङ्गानि सतैव मत्या प्रातः पठन्तो मानसाश्च ते पुत्रपौत्रैश्च धनुरुधारै सत्कीर्तिभाज सुखिनो भवन्तु। सत्कीर्तिभाज सुखिनो भवन्तु। सत्कीर्तिभाज सुखिनो भवन्तु। द्वादशलिङ्गस्तोत्रं सम्पूर्णम्।